परमात्मने नमः अथ पञ्चमोऽध्यायः अर्जुन उवाच संन्यासं कर्मणां कृष्ण पुनर्योगं च शंससे यस्येय एतयोरेकम् तन्मे ब्रूहे सुनिश्चितम् श्रीभगवानुवाच संन्यासः कर्मयोगश्च निःसेयसकरावुभौ तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते ज्ञेयः स नित्यसंन्यासी यो न न काङ्क्षते निर्दन्द्वो हे महाबाहो बन्धात् प्रमुच्यते साङ्ख्ययोगौ पृथक् बालाः प्रवदन्ते न पण्डितः एकमप्यास्थिता सम्य गुभयोर्विन्दते फलम् यत्साङ्ख्ये प्राप्यते स्थानं तद्योगैरपि गम्यते एकं साङ्ख्यं च योगं च यः पश्यति स पश्यते संन्यासस्तु महाबाहो दुःखमाप्तो मयोगतः योगयुक्तो मुनिर्ब्रह्म न चिरेणाधिगच्छते योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मभूतात्मा कुर्वन्नपि न लिप्यते नैव किञ्चित् करोमीति युक्तो मन्ये तत्त्ववेत् पश्यन् शृण्वन् पृशन् जिग्रहन् नश्नन् गच्छन् स्वपन्श्वसन् प्रलपन् विसृजन् गृहिणन् नुन्मिषन्निमिषन् नवे इन्द्रियाणेन्द्रियार्थेषु वर्तन्त इति धारयन् ब्रह्मण्याधाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्तेन स पापेन काये कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ते सङ्गं त्यक्त्वात्मशुद्धये युक्तकर्मफलं त्यक्त्वा शान्तिमाप्नोति नैश्चिकीम् अयुक्तः कामकारेण फले शक्तो निबध्यते सर्वकर्माणि मनसा सैन्यशास्ते सुखं वशे नवद्वारे पुरे देहे नैव कुर्वन्न कारयान् न कर्तृत्वं न कर्माणि लोकस्य सृजते प्रभुः न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते न दत्ते कस्यचित् पापं न चैव सुकृतं विभोः अज्ञानेनावृतं ज्ञानं तेन जन्तवः ज्ञानेन तो तद् ज्ञानं येषां नाशेतमात्मनः तेषामादित्यवज्ञानं प्रकाशयति तत्परां तद्बुधयस्तदात्मानस्तन्निष्ठा तत तत्परायणः गच्छन्त्य पुनरावृत्य ज्ञाननिर्धूतकल्मषः विद्याविनयसम्पन्ने ब्राह्मणे गविहस्तिने शुने चैव श्वपाके च पण्डितः समदर्शिनः इहैव तेर्जितः सर्गो येषां सम्यस्थितं मनः निर्दोषं हे समं ब्रह्मा तस्माद् ब्रह्मणि ते स्थितः नः प्रहरिष्येत् प्रियं प्राप्य नो द्विज्येत् प्राप्य चाप्रिया स्थिरबुद्धेरसम्मूढ ब्रह्मविद्ब्रह्मणि स्थितः बाह्यस्पर्शेष्वशक्तात्मा विन्दचात्मनि यत् सुखं सब्रह्मयोगयोक्तात्मा सुखमक्षयमश्नुते ये हि संस्पर्शजाभोगा दुःखयो नय एव ते आर्यन्तवन्तः कौन्तेय न तेषो रमते बुधः शक्नोति हैव यः सोढुम् प्राक्षरैरविमुक्षणान् कामक्रोधोद्भवं वेगं स युक्तः स सुखे नरः योऽन्तः सुखोऽन्तरारामस्तथान्तर्ज्योतिरेवयः स योगे ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छते लभन्ते ब्रह्मनिर्वाण मृषयः क्षेणकल्मषः छिन्नद्वेदायतात्मानः सर्वभूतहिते रतः कामक्रोधवियोक्तानां यतेनां यतचेतसा अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनां स्पर्शान् कृत्वा बहिर्बाह्यांश्च चक्षुश्चैवान्तरे ब्रुवः प्राणापानौ समौ कृत्वा नाशाभ्यन्तरचारिणौ यतेन्द्रियमनोबुद्धेर्मुनिर्मोक्षपरायणः विगत्ते चाभयक्रोधो यः सदा मुक्त एव भोक्तारं यज्ञतपसाम् सर्वलोकमहेश्वरा सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छते ॐ तच्छदिति श्रीमद्भगवद्गीतासोसुपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्री कृष्णार्जुनसंवादे कर्मसंन्यासयोगो नाम पंचमोध्यायः